दुर्गार्तिशमनी दुर्गापद्विनिवारिणी दुर्गमच्छेदिनी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोद्धारिणी दुर्गनिहन्त्री दुर्गमापहा दुर्गमज्ञानदा दुर्गदैत्यलोकदवानला दुर्गमा दुर्गमालोका दुर्गमात्मस्वरूपिणी दुर्गमार्गप्रदा दुर्गमविद्या दुर्गमाश्रिता दुर्गमज्ञान संस्थान दुर्गमध्यान भासिनी दुर्गमोहा दुर्गमगा दुर्गमार्थस्वरूपिणी दुर्गमासुर संहन्त्री दुर्गमायुधधारिणी दुर्गमाङ्गी दुर्गमदा दुर्गम्या दुर्गमेश्वरी दुर्गभीमा दुर्गभामा दुर्गभा दुर्गधारिणी। सोममराति यतो निदहाति वेदः स नः पश्यदति दुर्गाणि विश्वानावेव सिन्धुम् दुरितात्यग्निः तामग्निवर्णाम् तपसा ज्वलन्तीम् वैरोचनीम् कर्मफलेषु जुष्टाम् दुर्गाम् देवीगुम् शरणमहम् प्रपद्ये सुतरसि तरसे नमः। अग्ने त्वम् पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूष पृथ्वी बहुला न उर्वी भवातोकायतनयाय शम्योः विश्वानि नो दुर्गः जातवेदः सिन्धुन्न नावादुरितातिवर्षि अग्ने अत्रिवन्मनसा गृह्णानोऽस्माकम् बोध्यपिता तनूना पृतनाजितगुम् सहमानमुग्रमग्निगुम् भुवेम परमात् सदस्तात् स नः पश्यदति दुर्गाणि विश्वाशामद्देवो अतिदुरितात्यग्निः रत्नोषिकमेभ्यो अध्वरेषु सनाच होतानव्यश्च सत्सि स्वाञ्चाग्ने तनुवम् पिप्रयस्वास्मभ्यम् च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तम् तवेन्द्र विष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीम् लोक इह मादयन्ताम्। कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गे प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः। अथ देव्याः कवचम्। ॐ अस्य श्रीचण्डीकवचस्य ब्रह्मा ऋषिः अनुष्टुप् चामुण्डा देवता अङ्गन्यासोक्तमातरो बीजम् दिग्बन्धदेवतास्तत्त्वम् श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमश्चण्डिकायै। मार्कण्डेय उवाच। ॐ यद्गुह्यम् परमम् लोके सर्वरक्षाकरम् नृणाम् यन्न कस्यचिदाख्यातम् तन्मे ब्रूहि पितामह। ब्रह्मोवाच। अस्ति गुह्यतमम् विप्र सर्वभूतोपकारकम् देव्यास्तु कवचम् पुण्यम् तच्छृणुष्व महामुने। प्रथमम् शैलपुत्री च द्वितीयम् ब्रह्मचारिणी। तृतीयम् चन्द्रघण्टेति कूष्माण्डेति चतुर्थकम्। पञ्चमम् स्कन्दमातेति षष्ठम् कात्यायनीति च। सप्तमम् कालरात्रीति महागौरीति चाष्टमम्। नवमम् सिद्धिदात्री च नवदुर्गाः प्रकीर्तिताः। उक्तान्येतानि नामानि ब्रह्मणैव महात्मना। अग्निना दह्यमानस्तु शत्रुमध्ये गतो रणे। विषमे दुर्गमे चैव भयार्ताः शरणम् गताः। न तेषाम् जायते किञ्चिदशुभम् रणसङ्कटे। नापदम् तस्य पश्यामि शोकदुःखभयम् न हि। यैस्तु भक्त्या स्मृता नूनम् तेषाम् वृद्धिः प्रजायते। ये त्वाम् स्मरन्ति देवेशि रक्षसे तान्न संशयः। प्रेतसंस्था तु चामुण्डा वाराही महिषासना। ऐन्द्री गजसमारूढा वैष्णवी गरुडासना। माहेश्वरी वृषारूढा कौमारी शिखिवाहना। लक्ष्मीः पद्मासना देवी पद्महस्ता हरिप्रिया। श्वेतरूपधरा देवी ईश्वरी वृषवाहना। ब्राह्मी हंससमारूढा सर्वाभरणभूषिता। इत्येता मातरः सर्वाः सर्वयोगसमन्विताः। नानाभरणशोभाढ्या नानारत्नोपशोभिताः। दृश्यन्ते रथमारूढा देव्यः क्रोधसमाकुलाः। शङ्खम् चक्रम् गदाम् शक्तिम् हलम् च मुसलायुधम्। खेटकम् तोमरम् चैव परशुम् पाशमेव च। कुन्तायुधम् त्रिशूलम् च शार्ङ्गमायुधमुत्तमम्। दैत्यानाम् देहनाशाय भक्तानामभयाय च। धारयन्त्यायुधानीत्थम् देवानाम् च हिताय वै। नमस्तेऽस्तु महारौद्रे महाघोरपराक्रमे। महाबले महोत्साहे महाभयविनाशिनि। त्राहि माम् देवि दुष्प्रेक्ष्ये शत्रूणाम् भयवर्धिनि। प्राच्याम् रक्षतु मामैन्द्री आग्नेय्यामग्निदेवता। दक्षिणेव तु वाराही नैऋत्याम् खड्गधारिणी। प्रतीच्याम् वारुणी रक्षेत् वायव्याम् मृगवाहिनी। उदीच्याम् पातु कौमारी ऐशान्याम् शूलधारिणी। ऊर्ध्वम् ब्रह्माणि मे रक्षेदधस्ताद्वैष्णवी तथा। एवम् दश दिशो रक्षेच्चामुण्डा शववाहना। जया मे चाग्रतः पातु विजया पातु पृष्ठतः। अजिता वामपार्श्वे तु दक्षिणे चापराजिता। शिखामुद्योतिनी रक्षेदुमामूर्ध्नि व्यवस्थिता। मालाधरी ललाटे च भ्रुवौ रक्षेद्यशस्विनी। त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके। शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी। कपोलौ कालिका रक्षेत् कर्णमूले तु शाङ्करी। नासिकायाम् सुगन्धा च उत्तरोष्ठे च चर्चिका। अधरे चामृतकला जिह्वायाम् च सरस्वती। दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका। घण्टिकाम् चित्रघण्टा च महामाया च तालुके। कामाक्षी चिबुकम् रक्षेद्वाचम् मे सर्वमङ्गला। ग्रीवायाम् भद्रकाली च पृष्ठवंशे धनुर्धरी। नीलग्रीवा बहिः कण्ठे नालिकाम् नलकूबरी। स्कन्धयोः खड्गिनी रक्षेद्बाहू मे वज्रधारिणी। हस्तयोर्दण्डिनी रक्षेदम्बिका चाङ्गुलीषु च। नखाञ्छूलेश्वरी रक्षेत् कुक्षौ रक्षेत् कुलेश्वरी। स्तनौ रक्षेन्महादेवी मनःशोकविनाशिनी। हृदये ललिता देवी उदरे शूलधारिणी। नाभौ च कामिनी रक्षेद्गुह्यम् गुह्येश्वरी तथा। पूतना कामिका मेढ्रम् गुदे महिषवाहिनी। कट्याम् भगवती रक्षेज्जानुनी विन्ध्यवासिनी। जङ्घे महाबला रक्षेत् सर्वकामप्रदायिनी। गुल्फयोर्नारसिंही च पादपृष्ठे तु तैजसी। पादाङ्गुलीषु श्रीरक्षेत् पादाधस्तलवासिनी। नखान् दंष्ट्राकराली च केशांश्चैवोर्ध्वकेशिनी। रोमकूपेषु कौबेरी त्वचम् वागीश्वरी तथा। रक्तमज्जावसा मांसान्यस्थिमेदांसि पार्वती। अन्त्राणि कालरात्रिश्च पित्तम् च मुकुटेश्वरी। पद्मावती पद्मकोशे कफे चूडामणिस्तथा। ज्वालामुखी नखज्वालामभेद्या सर्वसन्धिषु। शुक्रम् ब्रह्माणि मे रक्षेच्छायाम् छत्रेश्वरी तथा। अहङ्कारम् मनोबुद्धिम् रक्षेन्मे धर्मधारिणी। प्राणापानौ तथा व्यानमुदानम् च समानकम्। वज्रहस्ता च मे रक्षेत् प्राणम् कल्याणशोभना। रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी। सत्त्वम् रजस्तमश्चैव रक्षेन्नारायणी सदा। आयु रक्षतु वाराही धर्मम् रक्षतु वैष्णवी। यशः कीर्तिम् च लक्ष्मीम् च धनम् विद्याम् च चक्रिणी। गोत्रमिन्द्राणि मे रक्षेत् पशून्मे रक्ष चण्डिके। पुत्रान् रक्षेन्महालक्ष्मीर्भार्याम् रक्षतु भैरवी। पन्थानम् सुपथा रक्षेन्मार्गम् क्षेमकरी तथा। राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता। रक्षाहीनम् तु यत्स्थानम् वर्जितम् कवचेन तु। तत्सर्वम् रक्ष मे देवि जयन्ती पापनाशिनी। पदमेकम् न गच्छेत्तु यदीच्छेच्छुभमात्मनः। कवचेनावृतो नित्यम् यत्र यत्रैव गच्छति। तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः। यम् यम् चिन्तयते कामम् तम् तम् प्राप्नोति निश्चितम्। परमैश्वर्यमतुलम् प्राप्स्यते भूतले पुमान्। निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः। त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान्। इदम् तु देव्याः कवचम् देवानामपि दुर्लभम्। यः पठेत् प्रयतो नित्यम् त्रिसन्ध्यम् श्रद्धयान्वितः। दैवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः। जीवेद्वर्षशतम् साग्रमपमृत्युविवर्जितः। नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः। स्थावरम् जङ्गमम् चैव कृत्रिमम् चापि यद्विषम्। अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले। भूचराः खेचराश्चैव जलजाश्चोपदेशिकाः। सहजा कुलजा माला डाकिनी शाकिनी तथा। अन्तरिक्षचरा घोरा डाकिन्यश्च महाबलाः। ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः। ब्रह्मराक्षसवेतालाः कूष्माण्डा भैरवादयः। नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते। मानोन्नतिर्भवेद्राज्ञस्तेजो वृद्धिकरम् परम्। यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले। जपेत् सप्तशतीम् चण्डीम् कृत्वा तु कवचम् पुरा। यावद्भूमण्डलम् धत्ते सशैलवनकाननम्। तावत्तिष्ठति मेदिन्याम् सन्ततिः पुत्रपौत्रिकी। देहान्ते परमम् स्थानम् यत्सुरैरपि दुर्लभम्। प्राप्नोति पुरुषो नित्यम् महामाया प्रसादतः। लभते परमम् रूपम् शिवेन सह मोदते। ॐ इति देव्याः कवचम् सम्पूर्णम्। अथ अर्गलास्तोत्रम्। ॐ अस्य श्री अर्गलास्तोत्रमहामन्त्रस्य विष्णुर्ऋषिः अनुष्टुप् छन्दः श्रीमहालक्ष्मीर्देवता श्रीजगदम्बा प्रीतये सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमश्चण्डिकायै। मार्कण्डेय उवाच। ॐ जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते। जय त्वं देवि चामुण्डे जय भूतार्तिहारिणि जय सर्वगते देवि कालरात्रि नमोऽस्तु ते। मधुकैटभविद्रावि विधातृवरदे नमः। रूपं देहि जयं देहि यशो देहि द्विषो जहि महिषासुरनिर्नाशि भक्तानां सुखदे नमः। रूपं देहि जयं देहि यशो देहि द्विषो जहि रक्तबीजवधे देवि चण्डमुण्डविनाशिनि रूपं देहि जयं देहि यशो देहि द्विषो जहि शुम्भस्यैव निशुम्भस्य धूम्राक्षस्य च मर्दिनि रूपं देहि जयं देहि यशो देहि द्विषो जहि वन्दिताङ्घ्रियुगे देवि सर्वसौभाग्यदायिनि रूपं देहि जयं देहि यशो देहि द्विषो जहि अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनि रूपं देहि जयं देहि यशो देहि द्विषो जहि न तेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपं देहि जयं देहि यशो देहि द्विषो जहि स्तुवद्भ्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनि रूपं देहि जयं देहि यशो देहि द्विषो जहि चण्डिके सततं ये त्वामर्चयन्तीह भक्तितः रूपं देहि जयं देहि यशो देहि द्विषो जहि देहि सौभाग्यमारोग्यं देहि मे परमं सुखम्। रूपं देहि जयं देहि यशो देहि द्विषो जहि विधेहि द्विषतां नाशं विधेहि बलमुच्चकैः रूपं देहि जयं देहि यशो देहि द्विषो जहि विधेहि देवि कल्याणं विधेहि परमां श्रियम्। रूपं देहि जयं देहि यशो देहि द्विषो जहि सुरासुरशिरोरत्ननिघृष्टचरणेऽम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु। रूपं देहि जयं देहि यशो देहि द्विषो जहि प्रचण्डदैत्यदर्पघ्ने चण्डिके प्रणताय मे। रूपं देहि जयं देहि यशो देहि द्विषो जहि चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरि। रूपं देहि जयं देहि यशो देहि द्विषो जहि कृष्णेन संस्तुते देवि शश्वद्भक्त्या सदाम्बिके। रूपं देहि जयं देहि यशो देहि द्विषो जहि हिमाचलसुतानाथ संस्तुते परमेश्वरि। रूपं देहि जयं देहि यशो देहि द्विषो जहि इन्द्राणीपति सद्भाव पूजिते परमेश्वरि। रूपं देहि जयं देहि यशो देहि द्विषो जहि देवि प्रचण्डदोर्दण्ड दैत्यदर्पविनाशिनि। रूपं देहि जयं देहि यशो देहि द्विषो जहि देवि भक्तजनोद्दामदत्तानन्दोदयेऽम्बिके। रूपं देहि जयं देहि यशो देहि द्विषो जहि पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीम् तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम्। इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः स तु सप्तशती संख्या वरमाप्नोति सम्पदाम्। ॐ इति देव्या अर्गलास्तोत्रं सम्पूर्णम्। सिद्धकुञ्जिकास्तोत्रम्। शिव उवाच। शृणु देवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम् येन मन्त्रप्रभावेण चण्डी जापः शुभो भवेत्। न कवचं नार्गलास्तोत्रम्। कीलकं न रहस्यकम्। न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनम्। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवानामपि दुर्लभम्। गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती। मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकम्। पाठमात्रेण संसिध्येत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे। ॐ ग्लौं हुं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डायै विच्चे। ज्वल हं सं लं छं फट् स्वाहा। नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनी। नमः कैटभहारिण्यै नमस्ते महिषार्दिनी। नमस्ते शुम्भहन्त्रै च निशुम्भासुरघातिनी। जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐङ्कारी सृष्टिरूपायै ह्रीङ्कारी प्रतिपालिका। क्लीङ्कारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी। विच्चे चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूं धूर्जटे पत्नी वां वीं वूं वागधीश्वरी। क्रां क्रीं क्रूं कालिका देवी शां शीं शूं मे शुभं कुरु। हुं हुं हुंकाररूपिण्यै जं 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 जम्भनादिनी। भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अं कं चं टं तं पं यं शं वीं दुं ऐं वीं हं क्षं धिजाग्रं धिजाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा। पां पीं पूं पार्वती पूर्णा खां खीं खूं खेचरी तथा। सां सीं सूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रम् मन्त्रजागर्ति हेतवे। अभक्तेनैव दातव्यम् गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत्। न तस्य जायते सिद्धि ररण्ये रोदनं यथा। रात्रे सूक्तम्। रात्रेति सूक्तस्य कुशिकऋषिः रात्रिर्देवता गायत्रे छन्दः श्रीजगदम्बा प्रीत्यर्थे सप्तशते पाठादौ जपे विनियोगः। रात्रे व्यख्यदायते पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियोऽधिता ओर्वप्रा अमर्त्या निवतो देव्यो उद्वताः ज्योतिषा बाधते तमाः निरस्वसारमस्कृतोषसं देव्या आयते अपेदुहासते तमाः सा नो अद्य यस्या वयं नितेयामन्न विक्ष्महि वृक्षेण वसतिं वयाः निग्रामासो अविक्षत निपद्वन्तो निपक्षिणाः निश्येनाश्चिदर्थिनाः यावया आवृत्या अमृगै यवयस्ते नमोऽर्म्ये। अथा नः सुतरा भव। उपमापेपिषत्तमः कृष्णं व्यक्तमस्थित उशर्णेव यातय। उपतेगा इवाकरं वृणीष्वदुहितर्दिवः रात्रिस्तोमन्न जिज्ञुषे। यावदादित्यस्तपति यावद्भ्राजति चन्द्रमाः यावद्वायुः प्लवायति तावज्जेव जया जया। येन केन प्रकारेण को हि नामनुजीवति परेषामुपकारार्थं यज्जीवति स जीवति। एतां वैश्वानरीं सर्वदेवान्नमोऽस्तु ते। न चोरभयं न च सर्पभयं न च व्याघ्रभयं न च मृत्युभयम्। यस्यापमृत्युर्न च मृत्युः सर्वं लभते सर्वं जयते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ। ॐ अहं रुद्रेभिरित्यष्टर्चस्य सूक्तस्य वागाम्भृणी ऋषिः श्री आदिशक्तिर्देवता त्रिष्टुप्छन्दः द्वितीया जगति श्रीजगदम्बा प्रीत्यर्थे जपे विनियोगः। ॐ अहं रुद्रेभिर्वसोभिश्चराम्यहमादित्यैरुत विश्वदेवैः। अहं मित्रावरुणो भाविभर्म्यहमिन्द्राग्नी अहमश्विनोभा। अहं सोमावाहनसं निधर्म्यहं त्वष्टारमुत पूषणं भगम्। अहं दधामि द्रवीणं हविष्माते सुप्राव्ये यजमानाय सुन्वते। अहं राष्ट्रे सङ्गमानेवसोनाञ्चिकितुषे प्रथमा यज्ञियानाम्। ताम् मा देवाव्यादधुः पुरुत्रा भूरिस्थात्राम् भूर्या भेषयन्ते। मया सो अन्नामत्तियो विपश्यति यः प्राणीति य एं शृणोत्युक्तम्। अमन्तवो मान्त उपक्षियन्ति श्रुधिश्रोतश्रद्धिवन्ते वदामि। अहमेव स्वयमिदं वदामि जुष्टम् देवेभिरुतमानुषेभिः। यं कामयेतन्तमुग्रं क्रोणोमि तं ब्रह्माणं तमृषिं तं सोमेधाम्। अहं रुद्राय धनुरातनोमि ब्रह्मद्विषे शरवेहन्तवा। अहं जनाय समदं कृणोम्यहं द्यावा पृथिवी आविवेश। अहं सोमे पितरामस्य मूर्ध्नन्मम योनिरप्स्वा अन्तः समुद्रे। ततो वितिष्ठे भुवनादो विश्वोतामोन्द्याम् वर्ष्मणोपस्पृशामि। अहमेव वाता इव प्रवाम्यारभामाणा भुवनानि विश्वा। परो दिवा पर एना पृथिव्यैतावती महिना सम्बभूव। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मताम्। रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः। ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः। कल्याण्यै प्रणतामृद्ध्यै सिद्ध्यै कूर्म्यै नमो नमः। नैरृत्यै भूभृतां लक्ष्म्यै शर्वाण्यै ते नमो नमः। दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः। अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः। नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति शब्दिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चेतनेत्यभिधीयते। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी भूतेषु लक्ष्मीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः। चितिरूपेण या कृत्स्नम् एतद् व्याप्य स्थिता जगत्। नमस्तस्यै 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 नमो नमः। सर्वभूतायना देवी भुक्तिमुक्तिप्रदायिनी त्वं स्तुता स्तुतयेका वा भवन्तु परमोक्तयः। सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवि नारायणे नमोऽस्तु ते। कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपरतौ शक्ति। महाचक्रे दंष्ट्रोद्धतवसुन्धरे वराहरूपिणी शिवे नारायणी नमोऽस्तु ते। नृसिंहरूपेणोग्रेण हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणी नमोऽस्तु ते। किरीटिनि महावज्रे सहस्रनयनोज्ज्वले वृत्रप्राणहरे चैन्द्रे नारायणी नमोऽस्तु ते। शिवदूते स्वरूपेण हतदैत्यमहाबले घोररूपे महारावे नारायणी नमोऽस्तु ते। दंष्ट्राकरालवदने शिरोमाला विभूषणे चामुण्डे मुण्डमदने नारायणी नमोऽस्तु ते। लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टि स्वदे ध्रुवे महारात्रि महाविद्ये नारायणी नमोऽस्तु ते। वेदे सरस्वती वरे भूतिवा प्रवितामसि नियते त्वं प्रसीदेशे नारायणी नमोऽस्तु ते। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवि दुर्गे देवि नमोऽस्तु ते। एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनि नमोऽस्तु ते। ज्वालाकरालमत्युग्रम् अशेषासुरसूदनं त्रिशूलं पातु नो भीतेः भद्रकाली नमोऽस्तु ते। हिनस्ति दैत्यतेजांसि स्वनेनापूयया जगत् सा घण्टा पातु नो देवि पापेभ्यो न सुतानिव। असुरासृग्वसापङ्क चर्चितस्ते करोज्ज्वलः शुभाय खड्गो भवतु चण्डिके त्वां नता वयम्। ह्रीङ्कारासनगर्भितानलशिखां सौः क्लीं कलां बिभ्रतीं सौवर्णाम्बरधारिणीं वरसुधाधौतां त्रिनेत्रोज्ज्वलां वन्दे पुस्तकपाशमङ्कुशधरां स्रग्भूषितामुज्ज्वलां त्वां गौरीं त्रिपुरां परात्परकलां श्रीचक्रसञ्चारिणीम्। अस्य श्रीशुद्धशक्तिमाला महामन्त्रस्य उपस्थेन्द्रियाधिष्ठायी वरुणादित्यऋषिः दैवी गायत्री छन्दः सात्विकककारभट्टारकपीठस्थित कामेश्वराङ्कनिलया महाकामेश्वरी श्रीललिता भट्टारिका देवता। ऐं बीजम् क्लीं शक्तिः सौः कीलकम्। मम खड्गसिद्ध्यर्थे सर्वाभीष्टसिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। आरक्ताभां त्रिनेत्रामरुणिमवसनां रत्नताटङ्करम्यां हस्ताम्भोजैः सपाशाङ्कुशमदनधनुः सायकैर्विस्फुरन्तीम् आपीनोत्तुङ्गवक्षोरुहकलशलुठत्तारहारोज्ज्वलाङ्गीम् ध्यायेदम्भोरुहस्थामरुणिमवसनामीश्वरीमीश्वराणाम्। ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः। ॐ नमस्त्रिपुरसुन्दरी हृदयदेवी शिरोदेवी शिखादेवी कवचदेवी नेत्रदेवी अस्त्रदेवी कामेश्वरी भगमालिनी नित्यक्लिन्ने भेरुण्डे वह्निवासिनी महावज्रेश्वरी शिवदूति त्वरिते कुलसुन्दरी नित्ये नीलपताके विजये सर्वमङ्गले ज्वालामालिनी चित्रे महानित्ये परमेश्वर परमेश्वरी मित्रेशमयी षष्ठीशमयी बुद्धिशमयी चर्यानाथमयी लोपामुद्रमयी अगस्त्यमयी कालतापसमयी धर्माचार्यमयी मुक्तकेशीश्वरमयी दीपकलानाथमयी विष्णुदेवमयी प्रभाकरदेवमयी तेजोदेवमयी मनोजदेवमयी कल्याणदेवमयी वासुदेवमयी रत्नदेवमयी श्रीरामानन्दमयी अणिमासिद्धे लघिमासिद्धे गरिमासिद्धे महिमासिद्धे ईशित्वसिद्धे वशित्वसिद्धे प्राकाम्यसिद्धे भुक्तिसिद्धे इच्छासिद्धे प्राप्तिसिद्धे सर्वकामसिद्धे ब्राह्मी माहेश्वरी कौमारी वैष्णवी वाराही माहेन्द्री चामुण्डे महालक्ष्मी सर्वसंक्षोभिणी सर्वविद्राविणी सर्वाकर्षिणी सर्ववशङ्करी सर्वोन्मादिनी सर्वमहाङ्कुशे सर्वखेचरी सर्वबीजे सर्वयोने सर्वत्रिखण्डे त्रैलोक्यमोहनचक्रस्वामिनी प्रकटयोगिनी कामाकर्षिणी बुद्ध्याकर्षिणी अहङ्काराकर्षिणी शब्दाकर्षिणी स्पर्शाकर्षिणी रूपाकर्षिणी रसाकर्षिणी गन्धाकर्षिणी चित्ताकर्षिणी धैर्याकर्षिणी स्मृत्याकर्षिणी नामाकर्षिणी बीजाकर्षिणी आत्माकर्षिणी अमृताकर्षिणी शरीराकर्षिणी सर्वासा परिपूरकचक्रस्वामिनी गुप्तयोगिनी अनङ्गकुसुमे अनङ्गमेखले अनङ्गमदने अनङ्गमदनातुरे अनङ्गरेखे अनङ्गवेगिनी अनङ्गाकुशे अनङ्गमालिनी सर्वसंक्षोभणचक्रस्वामिनी गुप्ततरयोगिनी सर्वसंक्षोभिणी सर्वविद्राविणी सर्वाकर्षिणी सर्वाह्लादिनी सर्वसम्मोहिनी सर्वस्तम्भिनी सर्वजृम्भिणी सर्ववशङ्करी सर्वरञ्जनी सर्वोन्मादिनी सर्वार्थसाधिके सर्वसम्पत्तिपूरणी सर्वमन्त्रमयी सर्वद्वन्द्वक्षयङ्करी सर्वसौभाग्यदायकचक्रस्वामिनी सम्प्रदाययोगिनी सर्वसिद्धिप्रदे सर्वसम्पत्प्रदे सर्वप्रियङ्करी सर्वमङ्गलकारिणी सर्वकामप्रदे सर्वदुःखविमोचनी सर्वमृत्युप्रशमनी सर्वविघ्ननिवारिणी सर्वाङ्गसुन्दरी सर्वसौभाग्यदायिनी सर्वार्थसाधकचक्रस्वामिनी कुलोत्तीर्णयोगिनी सर्वज्ञे सर्वशक्ते सर्वैश्वर्यप्रदायिनी सर्वज्ञानमयी सर्वव्याधिविनाशिनी सर्वाधारस्वरूपे सर्वपापहरे सर्वानन्दमयी सर्वरक्षास्वरूपिणी सर्वेप्सितफलप्रदे सर्वरक्षाकरचक्रस्वामिनी निगर्भयोगिनी वशिनी कामेश्वरी मोदिनी विमले अरुणे जयिनी सर्वेश्वरी कौलिनी सर्वरोगहरचक्रस्वामिनी रहस्ययोगिनी बाणिनी चापिनी पाशिनी अङ्कुशिनी महाकामेश्वरी महावज्रेश्वरी। महाभगमालिनी सर्वसिद्धिप्रदचक्रस्वामिनी अतिरहस्ययोगिनी श्री श्री महाभट्टारिके सर्वानन्दमयचक्रस्वामिनी परापररहस्ययोगिनी त्रिपुरे त्रिपुरेशी त्रिपुरासिद्धे त्रिपुराम्बा महात्रिपुरसुन्दरी महामहेश्वरी महामहाराज्ञी महामहाशक्ते महामहागुप्ते महामहाज्ञप्ते महामहानन्दे महामहास्कन्दे महामहाशये महामहाश्रीचक्रनगरसाम्राज्ञी नमस्ते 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 नमः। एषा विद्या महासिद्धिदायिनी स्मृतिमात्रतः अग्निवातमहाक्षोभे राजा राष्ट्रस्य विप्लवे लुण्ठने तस्करभये सङ्ग्रामे सलिलप्लवे समुद्रयानविक्षोभे भूतप्रेतादिके भये अपस्मारज्वरव्याधिमृत्युक्षामादिजे भये शाकिनी पूतना यक्षरक्षः कूष्माण्डजे भये मित्रभेदे ग्रहभये व्यसनेष्वाभिचारिके अन्येष्वपि च दोषेषु मालामन्त्रम् स्मरेन्नरः सर्वोपद्रवनिर्मुक्तः साक्षात् शिवमयो भवेत्। आपत्काले नित्यपूजाम् विस्तारात् कर्तुमारभेत्। एकवारम् जपध्यानम् सर्वपूजाफलम् लभेत्। नवावरणदेवीनाम् ललिताया महौजसः एकत्र गणनारूपो वेदवेदाङ्गगोचरः सर्वागमरहस्यार्थस्मरणात् पापनाशिनी ललिताया महेशान्या माला विद्या महीयसी नरवश्यं नरेन्द्राणां वश्यं नारीव शङ्करम् अणिमादिगुणैश्वर्यं रञ्जनं पापभञ्जनम् तत्तदावरणस्थायि देवता वृन्दमन्त्रकम् मालामन्त्रं परं गुह्यं परं धाम प्रकीर्तितम् शक्तिमाला पञ्चधा स्याच्छिवमाला च तादृशी तस्मात् गोप्यतरात् गोप्यं रहस्यं भुक्तिमुक्तिदम्। इति श्रीवामकेश्वरतन्त्रे उमामहेश्वरसंवादे श्रीदेवी खड्गमाला स्तोत्ररत्नम् सम्पूर्णम्।